नमस्ते प्रिय श्रोतारः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी मुख्यमन्त्रिणः स्थानत्यागात् प्रतिसन्धिं गते मणिपूर राज्ये राष्ट्रपति द्रौपदी मुर्मू राष्ट्रपति प्रशासनाय विज्ञापनं कृता अस्ति। नूतन मुख्यमन्त्रिणः निर्णये इतः परं भाजपा नेतृत्वं न अशक्नोत्। मोदी ट्रम्प परस्परदर्शनम् अमेरिका राष्ट्रे वैट् हौस् नाम राष्ट्रपति भवने सम्भवति स्म। अमेरिका राष्ट्रात् नूतन युद्धोपकरणानि क्रेतुं पद्धतिम् आविष्करोतीति कथ्यते। अमेरिका राष्ट्रस्य प्रधान व्यवसाय प्रमुखः इलोन् मस्क् महोदयेन साकं स्टार्लिङ्क्स् विद्युद्वाहनव्यवसायमेखला AI निक्षेपसाध्यता च परस्परसहकरणमेखलायां चर्चा भविष्यतीति श्रूयते। प्रमुख सुवर्णव्यवसायी बॉबी चेम्मण्णूर् स्वस्य व्यापाररङ्गात् विरामसूचनां वार्तासम्मेलने अदात्। साम् सिबिन् इति स्वस्य जामातुना साकमेव सः वार्तासम्मेलने भाविपद्धतिं च अवदत्। आगामिषु वर्षेषु सुवर्णव्यापारनियन्त्रणं जामात्रोः हस्तेषु परिवर्तयेत् इति सोवाच। धन्यवादः।